अथ 75तमः सर्गः। रामदाशरथे वीरवीर्यम् ते श्रूयतेऽद्भुतम् धनुषो भेदनम् चैव निखिलेन मया श्रुतम् तदद्भुतमचिन्त्यम् च भेदनम् धनुषस्तथा तच्छ्रुत्वाहमनुप्राप्तो धनुर्गृह्या परम् शुभम् तदिदम् घोरसङ्काशम् जामदग्न्यम् महद्धनुः पूरयस्व शरेणैव स्वबलम् दर्शयस्व च तदहम् ते बलम् दृष्ट्वा धनुषोऽप्यस्य पूरणे द्वन्द्वयुद्धम् प्रदास्यामि वीर्यश्लाघ्यमहम् तव तस्य तद्वचनम् श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् क्षत्ररोषात् प्रशान्तस्त्वम् ब्राह्मणश्च महातपाः बालानाम् मम पुत्राणामभयम् दातुमर्हसि भार्गवाणाम् कुले जातः स्वाध्यायव्रतशालिनाम् सहस्राक्षे प्रतिज्ञाय शस्त्रम् प्रक्षिप्तवानसि सत्त्वम् धर्मपरो भूत्वा कश्यपाय वसुन्धरा दत्त्वा वनमुपागम्य महेन्द्रकृतकेतनः मम सर्वविनाशाय सम्प्राप्तस्त्वम् महामुने न चैकस्मिन् हते रामे सर्वे जीवामहे वयम् ब्रुवत्येवम् दशरथे जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यम् राममेवाभ्यभाषत इमे द्वे धनुषी श्रेष्ठे दिव्ये लोकाभिपूजिते दृढे बलवती मुख्ये सुकृते विश्वकर्मणा अनुसृष्टम् सुरैरेकम् त्र्यम्बकाय युयुत्सवे त्रिपुरघ्नम् नरश्रेष्ठभग्नम् काकुत्स्थयत्वया इदम् द्वितीयम् दुर्धर्षम् विष्णोर्दत्तम् सुरोत्तमैः तदिदम् वैष्णवम् रामधनुः परपुरञ्जयम् समानसारम् काकुत्स्थरौद्रेण धनुषात्विदम् तदा तु देवताः सर्वाः पृच्छन्ति स्म पितामहम् शितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया अभिप्रायम् तु विज्ञाय देवतानाम् पितामहः विरोधम् जनयामास तयोः सत्यवताम् वरः विरोधे तु महद्युद्धमभवद्रोमहर्षणम् श्रुतिकण्ठस्य विष्णोश्च परस्परजयैषिणोः तदा तु जृम्भितम् शैवम् धनुर्भीमपराक्रमम् हुङ्कारेण महादेवस्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागम्य सर्षिसङ्घः सचारणैः याचितौ प्रशमम् तत्र जग्मतुस्तौ सुरोत्तमौ जृम्भितम् तद्धनुर्दृष्ट्वा शैवम् विष्णुपराक्रमैः अधिकम् मेनिरे विष्णुम् देवाः सर्षिगणास्तथा धनुरुद्रस्तु सङ्क्रुद्धो विदेहेषु महायशाः देवरातस्य राजर्षेर्ददौ हस्ते ससायकम् इदम् च वैष्णवम् रामधनुः परपुरञ्जयम् ऋचीके भार्गवे प्रादाद्विष्णुः सन्न्यासमुत्तमम् ऋचीकस्तु महातेजाः पुत्रस्याप्रतिकर्मणः पितुर्मम ददौ दिव्यम् जमदग्नेर्महात्मनः न्यस्तशस्त्रे पितरिमे तपोबलसमन्विते अर्जुनो विदधे मृत्युम् प्राकृताम् बुद्धिमास्थितः वधमप्रतिरूपम् तु पितुः श्रुत्वा सुदारुणम् क्षत्रमुत्सादयम् रोषाज्जातम् जातमनेकशः पृथिवीम् चाखिलाम् प्राप्य कश्यपाय महात्मने यज्ञस्यान्ते ददम् राम दक्षिणाम् पुण्यकर्मणे दत्त्वा महेन्द्रनिलयस्तपो बलसमन्वितः श्रुत्वा तु धनुषो भेदम् ततोऽहम् द्रुतमागतः तदेवम् वैष्णवम् राम पितृपैतामहम् महत् क्षत्रधर्मम् पुरस्कृत्य गृह्णीष्व धनुरुत्तमम् योजयस्व धनुश्रेष्ठे शरम् परपुरञ्जयम् यदि शक्तोऽसि काकुत्स्थद्वन्द्वम् दास्यामि ते ततः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 75तमः सर्गः। अथ 76तमः सर्गः। श्रुत्वा तु जामदग्न्यस्य वाक्यम् दाशरथिस्तदा गौरवाद्यन्त्रितकथः पितू राममथाब्रवीत् कृतवानसि यत्कर्म श्रुतवानस्मि भार्गव अनुरुध्यामहे ब्रह्मन् पितुरानृण्यमास्थितः वीर्यहीनमिवाशक्तम् क्षत्रधर्मेण भार्गव अवजानासि मे तेजः पश्य मेऽद्य पराक्रमम् इत्युक्त्वा राघवः क्रुद्धो भार्गवस्य वरायुधम्
शरम् च प्रतिजग्राह हस्ताल्लघुपराक्रमः आरोप्य स धनो रामः शरम् सज्यम् चकारः जामदग्न्यम् ततो रामम् रामः क्रुद्धोऽब्रवीदिदम् ब्राह्मणोऽसीति पूज्यो मे विश्वामित्रकृतेन च तस्माच्छक्तो न ते राममोक्तुम् प्राणहरम् शरम् इमाम् वा त्वद्गतिम् राम तपोबलसमर्जितान् लोकानप्रतिमान् वापि हनिष्यामीति मे मतिः न ह्ययम् वैष्णवो दिव्यः शरः परपुरञ्जयः मोघः पतति वीर्येण बलदर्पविनाशनः वरायुधधरम् रामम् द्रष्टुम् सर्षिगणाः सुराः पितामहम् पुरस्कृत्य समेतास्तत्र सर्वशः गन्धर्वाप्सरसश्चैव सिद्धचारणकिन्नराः यक्षराक्षसनागाश्च तद्द्रष्टुम् महदद्भुतम् जडीकृते तदा लोके रामे वरधनुर्धरे निर्वीर्यो जामदग्न्योऽसौ रामो राममुदैक्षत तेजोभिर्गतवीर्यत्वाज्जामदग्न्यो जडीकृतः रामम् कमलपत्राक्षम् मन्दम् मन्दमुवाचः काश्यपाय मया दत्ता यदा पूर्वम् वसुन्धरा विषये मे न वस्तव्यमिति माम् काश्यपोऽब्रवीत् सोऽहम् गुरुवचः कुर्वन् पृथिव्यान्नवसे निशाम् तदा प्रभृति काकुत्स्थकृता मे काश्यपस्यः तामिमाम् मद्गतिम् वीरहन्तुम् नार्हसि राघव मनोजवम् गमिष्यामि महेन्द्रम् पर्वतोत्तमम् लोकास्त्वप्रतिमा राम निर्जितास्तपसा मया जहिताञ्छरमुख्येन मा भूत्कालस्य पर्ययः अक्षय्यम् मधुहन्तारम् जानामि त्वाम् सुरेश्वरम् धनुषोऽस्य परामर्शात् स्वस्ति तेऽस्तु परम् तप एते सुरगणाः सर्वे निरीक्षन्ते समागताः त्वामप्रतिमकर्माणमप्रतिद्वन्द्वमाहवे न चेयम् तव काकुत्स्थव्रीडा भवितुमर्हति त्वया त्रैलोक्यनाथेन यदहम् विमुखीकृतः शरमप्रतिमम् राममोक्तुमर्हसि सुव्रता शरमोक्षे गमिष्यामि महेन्द्रम् पर्वतोत्तमम् तथा ब्रुवति रामे तु जामदग्न्ये प्रतापवान् रामो दाशरथिः श्रीमांश्चिक्षेप शरमुत्तमम् सहतान् दृश्य रामेण स्वान् लोकांस्तपसार्जितान् जामदग्न्यो जगामाशु महेन्द्रम् पर्वतोत्तमम् ततो वितिमिराः सर्वा दिशश्चोपदिशस्तथा सुराः सर्षिगणा रामम् प्रशशंसुरुदायुधम् रामम् दाशरथिम् रामो जामदग्न्यः प्रपूजितः ततः प्रदक्षिणीकृत्य जगामात्मगतिम् प्रभुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 670तमः सर्गः।